श्री वेंकटेश्वर द्वादश मंजरिका स्तोत्रम। श्री वेंकटेश्वर द्वादश मंजरिका स्तोत्रम। इस दिव्य स्तोत्र के रचयिता प्राचीन ऋषि या भक्त है, जिन्होंने भगवान श्री वेंकटेश्वर की महिमा और उनके अनंत गुणों को काव्यात्मक रूप में प्रस्तुत किया है। यह स्तोत्र उनके अद्भुत स्वरूप, करुणा और भक्तवत्सलता का वर्णन करता है। श्री वेंकटेश द्वादश मंजरिका स्तोत्रम भगवान श्री वेंकटेश्वर को समर्पित है, जो विष्णु के कल्याणकारी और दयालु स्वरूप माने जाते हैं। इसे 12 सुंदर श्लोकों में लिखा गया है, जो उनकी उपासना का सर्वोत्तम साधन है। इस स्तोत्र के नियमित पाठ से साधक को मोक्ष रूपी सर्वोच्च फल प्राप्त होता है। यह स्तोत्र सभी प्रकार के पापों को हरता है और साधक को शुद्धि प्रदान करता है। भगवान श्री वेंकटेश्वर के प्रति अपार भक्ति और विश्वास उत्पन्न होता है। इसका पाठ जीवन में सौभाग्य, शांति और समृद्धि का आशीर्वाद देता है। भगवान के चरणों की शरण लेने से जीवन की सभी बाधाएं और कष्ट समाप्त हो जाते हैं। यह स्तोत्र साधक के मन और आत्मा को प्रभु के प्रति जागरूक करता है। श्री वेंकटेश्वर की कृपा साधक को हर परिस्थिति में संरक्षण प्रदान करती है। इस स्तोत्र का पाठ सुबह स्नान के बाद भगवान श्री वेंकटेश्वर की प्रतिमा या चित्र के सामने करना चाहिए। पाठ के दौरान मन में श्रद्धा और भगवान के प्रति समर्पण का भाव रखना आवश्यक है। श्री वेंकटेश्वर मंजरिका स्तोत्रम भगवान श्री वेंकटेश्वर की कृपा प्राप्त करने का एक अनमोल साधन है। इसकी हर पंक्ति भगवान के स्वरूप और उनके दिव्य गुणों को प्रकट करती है। जो भक्त इसे नियमित और श्रद्धा से पढ़ते हैं, उन्हें भगवान के परम आशीर्वाद और मोक्ष की प्राप्ति होती है। श्रीकल्याण गुणोल्लासं चिद्विलासं महोजसं शेषाद्रिमस्तकावासं श्रीनिवासं भजामहे। वाराहवेशभूलोकं लक्ष्मीमोहनविग्रहं वेदान्तगोचरं देवं वेङ्कटेशं भजामहे। सङ्गानामर्चिताकारं प्रसन्नमुखपङ्कजं विश्वविश्वम्भराधीशं विषादेशं भजामहे। कनत्कनकवेलाढ्यं करुणावरुणालयं श्रीवासुदेवचिन्मूर्तिं शेषाद्रीशं भजामहे। घनाघनं शेषाद्रि शिखरानन्दमन्दिरं श्रीचातकसंरक्षं सिंहाद्रिशं भजामहे। मङ्गलप्रदं पद्माक्षं कस्तूरीतिलकोज्ज्वलं तुलस्यादिमनःपूज्यं तीर्थाधीशं भजामहे। स्वामी पुष्करिणीतीर्थ वासं व्यासादिवर्णितं स्वाङ्घ्रिसूचितहस्ताब्जं सत्यरूपं भजामहे। श्रीमन्नारायणं श्रीशं ब्रह्माण्डासनतत्परं ब्रह्मण्यं सच्चिदानन्दं मोहातीतं भजामहे। अञ्जनाद्रीश्वरं लोक रञ्जनं मुनिरञ्जनं। भक्तातिभञ्जनं भक्त पारिजातं तमाश्रये। बिल्लिमनोहर्यं सत्यमनन्तं जगतां विभुं नारायणाचलपतिं सत्यानन्दं तमाश्रये। चतुर्मुखत्र्यम्बकाढ्यं सन्नुतार्थकदम्बकं ब्रह्मप्रमुखनित्राणं प्रधानपुरुषाश्रये। श्रीमत्पद्मासनाग्रस्त चिन्तितार्थप्रदायकं लोकैकनायकं श्रीमद् व्यङ्कटाद्रीशमाश्रये। व्यङ्कटाद्रिहरे स्तोत्रं द्वादशश्लोकसंयुत्तमा य पठेत सततं भक्त्या तस्य मुक्तिकरे स्थिता। सर्वपापहरं प्राहु वेङ्कटेशस्ताद्योचते त्वन्नामको वेङ्कटाद्रे स्मरतो वेङ्कटेश्वरः। सत्यसंस्मरणादेव मोक्षसाम्राज्यमाप्नुयात्। वेङ्कटेशपदद्वन्द्वं स्मरामि व्रजामि सदा। भूयाशरण्यो मे साक्षात् देवेशो भक्तवत्सलः। इति श्री वेङ्कटेश्वर द्वादश मंजरिका स्तोत्रम्।